योरावृणीमहे गातुं यज्ञाय धातुं यज्ञपतये दैवी स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातुवेदं शन्नोऽस्तु द्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यदिष्टदशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यश्च भव्यं कृतामृतस्वर्गेशानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायाकुष्ठपूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वमुदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं यक्रामत् शासनानशने अभि तस्माद् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिष्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यादिराज्यं ग्रीष्म यज्ञशरद्दविः सप्तास्यासन्परिदगः त्रिसप्तसमिदः कृताः देवा यज्ञं तन्वाणाः अबद्धं पुरुषं पशं तै यज्ञं बहिर्शिष्यो पुरुषं जातमकृतः तेन देवा यजन्त साध्याऋषगष्टगे तस्मात् यज्ञात् सर्वहुतः संवृतं वृषदाद्यं पशोगुस्तागुष्टग्रेवायव्यानाम् अरण्यान् ग्राम्याश्चगे तस्मात् यज्ञात् सर्वहुतः ऋजः सामानि जग्निरे छन्दागुंसि जग्निरे तस्मात् यदस्तस्मादजायत स्वस्ति गोविन्द गोविन्द धूपमग्रापयामि धूपं दर्शयामि प्रत्यक्षदीपं दर्शयामि नैवेद्यं समर्पयामि ॐ हं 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 इदमिदं ग्रहाणस्वाहा मध्ये मध्ये पानीयं समर्पयामि उत्तराभूषणं समर्पयामि हस्तो प्रक्षालयामि प्रक्षालयामि ताम्बूलं समर्पयामि मङ्गलनीराजनदीपं मङ्गलं कौसलेन्द्राय महनीय गुणात्मने సన్నాయి మేళం దీనిలో నాదస్వరంలో సరిగమ పదవి మాత్రమే అది వినబడుతూ ప్రదక్షిణం చేయాలి. సన్నాయి ముందుగా ఆరోహణ అవరోహణ అంతే. నీ పాటలు బాగున్నా తెలుసుగా ఆరోహణ అవరోహణ సరిగమ పదని